रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं पुनातु मां तत्सवितुर्वरेण्यं पुनातु मां तत्सवितुर्वरेण्यं घनमण्डलं ज्ञानघनात्मगम्यं त्रैलोक्यपूज्या त्रिगुणात्मरूपं समस्ततेजोमयदिव्यरूप पुनातु मां तत्सवितुर्वरेण्यं पुनातु मां तत्सवितुर्वरेण्यं पुनातु मां तत्सवितुर्वरेण्यं जनमण्डलं गूढा मति प्रबोधं धर्मस्य वृद्धि कुरुते जनाः यत्सर्वपाप क्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं पुनातु मां तत्सवितुर्वरेण्यं पुनातु मां तत्सवितुर्वरेण्यं जनमण्डलं वेद विदो वदन्ति गायन्ति जगच्चारणसिद्धसंघा यत् योगिनां योगजुषां च संघा पुनातु मां तत्सवितुर्वरेण्यं पुनातु मां तत्सवितुर्वरेण्यं पुनातु मां तत्सवितुर्वरेण्यं जनमण्डलं वेद विदोपगीतं यत् योगिनां योगपथानुगम्यं तत्सर्वं वेदं प्रणमामि सूर्यं तत्सर्ववेदं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं पुनातु मां तत्सवितुर्वरेण्यं।